गणेशपुराणं क्रीडाखण्ड प्रथमोऽध्यायः नारदस्योपदेशः। श्रीगणेशपुराण क्रीडाखण्डस्य विनायक अवतार कृतयुग। मुनयौचुः सम्यग् आख्यानमाख्यातं त्वया सूत महामते, सादरं श्रुतमस्माभिर्न च तृप्तिं गता वयम्। यथा न तृप्यते जन्तुरन्नमश्नन्ति निदिने, अन्यत् कथान्तरं ब्रूहि येन तृप्यामहे वयम्। सूतोवाच उक्तं चोपासनाखण्डं क्रीडाखण्डं वदामि वः। यथा कृतं गणेशेन नानादैत्यविहिंसनम्, साधुद्विज गवां चैव पालनं परमादरात्, तदहं सम्प्रवक्ष्यामि श्रूयतां स्थिरचेतसा। मुनयौचुः यावत् कथ्यते तत्पुराणं, तावत् अवर्धते श्रोतुमिच्छ। तस्मात् सम्यक् कथ्यतां सर्वलोकः, संसाराब्धेर्येन सद्य प्रमुच्येत्। सूतोवाच यदुक्तं ब्रह्मणा पूर्वं व्यासायामित तेजसे, भृगुणा सोमकान्ताय तदेतद्वब्रवीम्यहम्। व्यासोवाच पद्मयोने वद विभो गणेशचरितं शुभम्। यद्यद् रूपं समास्थाय यद्यच्च कृतवान् विभुः, कृपावता त्वया ब्रह्मन् मम वाक्यादुदीर्यताम्। उपासनाखण्डमिदं श्रुत्वा तृप्तिं नयामि च। येन येनावतारेण यं दैत्यं महाबलम्, अहनत् विकटस्तत्तत् कर्मास्य वक्तुमर्हसि। तदीयं बालचरितं लीला नानाविधा अपि, श्रुत्वा त्वद्वदनाम्भोजान् मनो निर्वृत्तिमेष्यति। सूतोवाच श्रुत्वा नानाविधान् प्रश्नान् उवाच कमलासनः। कथं नानाविधां दिव्यां व्यासाय परिपृच्छते, कथां नानाविधां दिव्यां व्यासाय परिपृच्छते। ब्रह्मोवाच साधु पृष्टं त्वया व्यास हृदयानन्दकारिणा, वक्तुर्विवर्धते प्रीतिः सादरे श्रोतरि प्रभो। अवाच्यम् अपि वक्तुं मे पुण्यश्लोके भवेत् त्वयि, शक्तिर्गरीयसी यद्वत् वक्तु श्रोतरि कथ्यताम्। इदानीं सर्वमाख्यासे गणेशचरितं तव, नानावतारान् कृत्वा स भूभारं हृतवान् विभुः। हत्वा नानाविधान् दैत्यान् स्वस्थाने स्थापयन् सुरान्, साधूनां पालनरतो दुष्टनिर्मूलनं क्षमः। इतिहासं शृणु मुने गणेशाख्यानसंश्रयम्, विष्टरश्रवसा प्रोक्तं श्रवणात् सर्वकामदम्।
विष्णुरुवाच युगे युगे भिन्ननामा गणेशो भिन्नवाहनः भिन्नकर्म भिन्नगुणो भिन्नदैत्यापहारकः सिंहारूढो दशभुजः कृते नाम्ना विनायकः तेजोरूपी महाकायः सर्वेषां वरदो वशी त्रेतायुगे बर्हिरूढः षड्भुजोऽप्यर्जुनच्चविः मयूरेश्वर नाम्ना च विख्यातो भुवनत्रये द्वापरे रक्तवर्णो सा चाक्कुरूढश्चतुर्भुजः गजानन इति ख्यातः पूजितसुरमाणवेः कलौ तु धूम्रवर्णो सा विश्वारूढो द्विहस्तवान् धूम्रकेतुरिति ख्यातो म्लेच्छानीकविनाशकृत् यं यं स दैत्यं हन्ति स्म तदिदानीं ब्रुवे मुनेम् अङ्गदेशीयनगरे रौद्रकेतुरबोद्विजः सर्वशास्त्रार्थतत्त्वज्ञो वेदवेदाङ्गपारगः समोजीवेनाग्निहोत्री सुरगो द्विजपूजकः ईश्वरोपासको नित्यं सर्वागमविशारदः यस्य पत्नी शारदाख्या रूपलावण्यशोभिता ईदृशे नाप्सरे मध्ये नाष्टासु नायिकास्वपि यद्वस्त्रनिर्जितश्चन्द्रश्चिन्तया क्षयमीवान् अनेकदिव्याभरणैर्भासयन्ति धरातलम् यथा नक्षत्रमालाभिर्भासते व्योममण्डलम् कदाचित् सा गर्भवती शारदोत्पललोचना शारदा शारदे मासी शरच्चन्द्रसुशोभिते शरीरतेजसा यस्य न प्राज्ञायत किञ्चन दोहदान् पूरयत्येष यं यं सा कामयत्सती एवं सा नवमीमासी यमलो सुषुवे सुतो अतिकान्ततरौ स्वान्तनन्दननावुभयोरुभो आजानुबाहु दीर्घाक्षो दृष्ट्वा प्रोवाच तत्पिता अद्यागमनृणु जातो धन्यमद्य तपो मम वंशो धन्यो जनुर्धन्यं यत्पुत्रो वीक्षितो मया अर्घ्याद्यैर्द्विजवर्यान् सम्पूज्य च गणाधिपम् स्वस्ति वाच्यं चकराशो मातृपूजनपूर्वकम् भक्त्याभ्युदयिकं श्राद्धं जातकर्म करोद्विजैः सम्पूज्य ब्राह्मणान् भक्त्या ददौ दानान्यनेकशः सुहृदो मानयामास वासो रत्नधनादिभिः नानावादित्रनिर्घोषैः शर्करां च गृहे गृहे दापयामास ताम्बूलं पुत्रजन्मसु निर्वृतः यथा धान्ये परो योगी प्राप्य सद्वस्त्वनुत्तमम् ततो दशाहेति ते सा वाक्कार्यद्विजपुङ्गवान् समर्च्य परया भक्त्या ज्योतिषशास्त्रविशारदान्
प्रचैतयोर्नाम किं कार्यं द्विजसत्तमाः अतीतानागतज्ञानाद्विचार्य कथयन्तु मे ते चोचो प्रणिधानेन देवान्तकनरान्तको नामणि अनयो ब्राह्मन्नन्वर्थे कुरु नो मते इति तद्वचनं श्रुत्वा द्विजभक्तिरतो द्विजः स्वशाकोक्तेन विधिना नामणि विदधे तथा ब्राह्मणान् भोजयामास सर्वांश्च नागरांस्तथा ववृधाते ततस्तौतो मेरुमन्दारसन्निभो यथा कच्चाश्रितौ तालो यथा वंशाङ्कुरौ बलात् यत्र यत्र पदन्यासं कुर्वाते तौ यदृच्छया रसातलगतस्यात्र शेषस्य नमते शिरः दृश्यते मण्डलं भाणोस्तिष्ठतो शिरसि स्थितं पितृप्रदर्शयन्तौ तौ कौतुकानि ब्रोषं तयोः कदाचिन्नारदोऽकस्मात् रौद्रकेतु गृहं ययो श्रुत्वा कीर्तिं बालकयोः कौतुकादग्रहीतुतो मूर्ध्याग्रायाङ्कमारोप्य पितरावदत्तयोः नारदोवाच श्रुत्वा कीर्तिं समायातः पुत्रयोरद्भुतां शुभाम् अग्रेऽद्भुततरा चापि भविष्यत्यनयोर्मुने महद्भाग्यं तव मुने यल्लब्धा विदृशौ सुतौ दृष्ट्वान्यो हर्षमायाति का वार्ता स्वजनस्य इत्याकर्ण्य शुभं वाक्यं नारदेन समीरितम् तावाहतुर्मुनिं नत्वा पितरौ नारदं तदा तव प्रसादात् बह्वायुः पुत्रयोरस्तु साम्प्रतम् अनुग्रहं कुरु तथा यथैतो वीर्यवत्तरो भवेतां लोकविख्यातो सर्वज्ञो रिपुदण्डिनो कवच रुद्रकेतो शारदायाः पुत्रयोर्भक्तिमीक्ष्य सः पञ्चाक्षरी महाविद्यामुभयोरुपदिष्टवान् उवाच पुत्रो कामारेरणया सम्प्रसाद्यत मस्तके भयहस्तं च स्थाप्यानुष्ठानमादिशत् एवमुक्त्वा तमामन्त्र्य रौद्रकेतुं महामुनिः ततस्वन्तर्ददे ब्रह्मन् नारदो दिव्यदर्शनः अन्तर्हिते मुनौ तौ च बधतां पितरौ मुदा अनुष्ठानाय तावज्ञम् अनुष्ठानाय नावज्ञां भवद्भ्यां सम्प्रदीयत अनुष्ठानाय नावज्ञां भवद्भ्यां सम्प्रदीयत इति श्रीमन्महागणेश्वरे महापुराणे क्रीडाखण्डे नारदोपदेशो नाम प्रथमोऽध्यायः।